श्रीमद्भगवद्गीता प्रथमाध्यायम् अर्जुन विषादयोगम्। धृतराष्ट्रमुवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुस्तवः मामकाः पाण्डवाश्चैव किमकुर्वत संजय। संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत्। पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मुं व्यूढां द्रुपदपुत्रेण तव शिष्येन धीमता। अत्र शूरमहेश्वास भीमार्जुनसमायुधि युयुधानो विराटाच्च द्रुपदश्च महारथः। दुष्टकेतुचेकितानः काशीराज च वीर्यवान् पुरजित्तु कुन्तीभोज च शैबश्च नरपुङ्गवः। युधामनुश्च विक्रान्त उत्तमौजा च वीर्यवान् सौभद्रो द्रौपदेया च सर्व एव महारथाः। अस्माकं तु विशिष्टा ये तानि बोधद्विजोत्तमा नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते। भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः मदर्त्य त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमे तेषां बलं भीमाभिरक्षितम्। अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। तस्य सञ्जनयन् हर्षं कुरुवृद्धः पितामहः सिंहनादं निनद्योच्चैः शङ्खं दद्मौ प्रतापवान्। ततः शङ्खा च भैर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सा शब्दस्तु मूलोऽभवत्। ततः श्वेतैर्हयैरुक्ते महति स्यन्दने स्थितौ माधवः पाण्डवाश्चैव दिव्यौ शङ्खौ प्रदद्मतुः। पाञ्चजन्यं ऋषिकेशः देवदत्तं धनुञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मवृकोदरः। अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलसहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकी च पराजितः। द्रुपदो द्रौपदेया च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक्। सा घोषो धार्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलोऽभ्यनुनादयन्। अतः व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते। अर्जुन उवाच सेनयोर्भयोर्मध्ये रथं स्थापयमेच्युता यावदेता निरीक्षेऽहं योद्धुकामान् अवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमाननवेक्षेऽहं या एतेऽत्र समागतः धातराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः। संजय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोर्भयोर्मध्ये स्थापयित्वा रथोत्तमम्
तत्र पश्यत् स्थितान् पार्थः पितॄनथ पितामहन् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा स्वसुरान् सुहृद चैव सेनयोर्भयोरपि तान् समीक्ष स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया पर्याविष्ट्यो विषीदन्निदमब्रवीत्। अर्जुनोवाच दृष्ट्वेमान् स्वजनान् कृष्णयोयुस्तोन् समुपस्थितान् सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुच्च शरीरे मे रोमहस्य च जायते गाण्डीवं संसते हस्तात् त्वच्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्त्यकाङ्क्षितं नो राज्यं भोगासुखानि च ता इमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाः स्वसुराः पौत्राः श्याला सम्बन्धिनस्तथा एतान हन्तुमिच्छामि ज्ञतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो हि किं नु मही कृते निहत्य दातराष्ट्रानः का प्रीतस्य जनार्दन पापामेवाश्रये तस्मान् हत्वेतानाततायिनः तस्मान्नार्हः वयं हन्तुं दातराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथं नाज्ञेयमस्माभिः पापादस्मान्निवर्तितं कुलक्षया कृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनः धर्मे नष्टे कुलप्रतस्नम् अधर्मोऽभिभवत्युता अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः शङ्करो नरकायैव कुलज्ञानं कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलज्ञानां वर्णसङ्करकारकैः उस्ताद्यन्ते जातिधर्माः कुलधर्मा च शाश्वतः उस्तन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुमा अहो बत महत्पापं कर्तुं व्यवस्थिता वयं यद्राज
सुखलोभेन हन्तुं स्वजना मुद्यताः यदि मम प्रतिकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् एवमुक्त्वार्जुनसङ्ख्ये रथोपस्थमुपाविशत् विसृज्य शशरं चापं शोकसंविघ्नमानसः इति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः।